भवताम् आचार्यकक्ष्यापाठ्यक्रमे शक्तिलक्षणाव्यञ्जनाप्रकरणान्यधिकृत्य यत् पत्रमस्ति तस्मिन् पत्रे शक्तिप्रकरणमधिकृत्य भवता एतावत्पर्यन्तं त्रयः पाठाः श्रुताः त्रिषु पाठेषु प्रथमे पाठे शक्तिस्वरूपम् अधिकृत्य विचारः अवबुद्धः द्वितीये च ग्राहकं किमिति शक्तिग्राहकमधिकृत्य विचारः कृतः तृतीये तु शक्तिविषये कौस्तुभमतनिरासः ज्ञातः तत्रैव प्रसङ्गे शब्दार्थयोः सङ्केतस्य अर्थात् तादात्म्यस्य स्वरूपं किं तन्मूलभूताभ्यासे प्रमाणं किम् इत्यादिविचारोऽपि ज्ञातः आहत्य पदपदार्थयोर् मध्ये वाच्यवाचक भावा परपरयाया शक्तिसंबंधः तस्यच संबंधस्य ग्रहः घटो इति तादात्म्यात् अर्थात् संकेताद् भवति तस्यच संकेतस्य मूलं शब्दार्थयोर् मध्ये विद्यमानः अभ्यासः सच अभ्यासः ईश्वरकृत एवैति पाठः त्रयस्य सारभूतः अंशः एतावत् पर्यन्तं भवता ज्ञातः इदानीम् अस्मिन् पाठे यतोहि गतपाठे भवता सङ्केतग्रहः शक्तिग्राहकः इति ज्ञातं घटोयम् इति तादात्म्यं यः सङ्केतो वर्तते स एव शक्तिं ग्राहयति इति भवता ज्ञातमस्ति

प्रणवः इति षष्ठीघटितप्रयोगो न स्यात् इति दूषणमुद्भाव्य तत्परिहाराय आरोपिताभेदघटिततादात्म्यस्वरूपं स्वीकृतं तथा सति अभेदस्य आरोपितत्वात् वास्तविकत्वाभावात् वास्तवं भेदमादाय षष्ठी उपपादयितुं शक्यते इति किन्तु प्रकृते पाठे वास् तवम अभेद मादायापि स दोष परिहर्तुं शक्यते इत्यारभ्य संकेताख्य तादात्म्यस्य ग्रहः कथं जायते इति विचारःस्फोट विचारः तत्प्रसङ्गे वाक्यपदीय कारिकाणां विवरणं इत्यादिकं सर्वं पाठे अस्मिन् उपलब्धते तस्मात् संकेतग्रह प्रक्रिया इति शीर्षके सत्यपि

విగతే పాఠే తాన పాఠేత్మ్యస్వం నిష్కృష్య ప్రతిపాదితనిశ్చయన కృత తాదత్మ్యమితి శబ్దస్ అభేదే ప్రసిద్ధావాత్ శబ్దా తాదా్యమి శబ్దాభేద్యర్థే పర్యవసానం తిరిగి अग्निशब्दोच्चारणे मुखे दाहापत्तिः स्यात् अग्नीति वा वर्णानुपूर्व्याः तदर्थस्य अनलस्य च अभेदात् अतः तादात्म्यं नाम तद्भिन्नत्वे ता सति तदभेदेन प्रतीयमानत्वम् इति निष्कर्षः विगतेषु पाठेषु कृतः भवता ज्ञातश्च एवञ्च

अर्थोपि बौद्धः इति बौद्धार्थविषये बौद्धशब्दविषये महती विप्रतिपत्तिर् वर्तते शास्त्रज्ञानां तदधिकृत्य बौद्धपदार्थमधिकृत्य अग्रिमे अन्यस्मिन् प्रक अन्यस्मिन् प्रकरे नागेशः स्वयं विचारयिष्यति तदिस् तदिदानीम् अस्माकम् अप्रकृतोऽयं विषयः किन्तु प्रकृते एतावदपेक्षितं शब्दार्थौ द्विविधौ बौद्धबाह्यौ बौद्धौ चेति तत्र బా్యో శబ్దామధ్యే నాదాత్మ్యం ప్రతీయతే అవి బౌద్ధయరే శబ్దాత్మ్యం స్వీక్రీయ తో మధ్యే విద్యమానత్మ్య వాస్తవాభేదే క్షతిర్నాస్ ఎద్ధి బుద్ధిదేశస్థన బుద్ధ విషయ ఇది

ಪ್ರಕೃತೆ ಪಾಠೆ ನಿಪಯತಿ ನಾಗೇಶ ಬೌದ್ಧಪದಾ ಅಧಿಕೃತ್ಯ ವಿಸ್ತರೇಣ ಪ್ರಕಾರ ಪ್ರಕರಾಂತರ ನಿರೂಪತಿ ಪ್ರಕೃತೆ ಅನುಪಯುಕ್ತೇತಿ ಅನಾ ಪ್ರಸ್ತೂಯತೆ ಶಬ್ದರ್ಥೋ ತೀಕಾರಾದ ಪುರೋವರ್ತಿ ಡಿತ್ಥಂ ವೀಕ್ಷ್ಯ ಕೋಯಂ ಇಾಮ ಜಿಜ್ಞಾಸ ಪ್ರಶ್ನ ಕ್ರಿಯೆ నామిజ్ఞాస ప్రశ్నస్ డిత్యమ్ ఉత్తరం చీయతే శబ్దా తాదాత్మ్యం న్యా తద అత్యభేదమాయ కశ్నస్ ఆకార్యాత్ ఉత్తరమీ డిథ్ నామో తథా నై దృశ్యస్మాత్వం వ్యవహారా ఈ शब्दार्थयो हो तादात्म्यम सिद्ध्यति अत्रेवं शंका भवति शब्दार्थयो हो वास्तव अभेद स्वीकारे बौद्धयो हो शब्दार्थयो हो वास्तव अभेद स्वीकारे अस्य अयम अर्थः इदं पदं इति षष्ठ्याः प्रयोगः कथम् यतो हि द्वयोः पदार्थयोः भेदे सप्त्येव षष्ठी यथा राज्ञः पुरुष इत्यादिषु दृष्टं नीलोघट इत्यादिषु भेदाभावः षष्ठ्यभावश्च दृष्टः एवं सति शब्दार्थयोः अभेदस्वीकारे अस्य अयमर्थः अस्यार्थस्य इदं पदम् इति षष्ठ्याः प्रयोगः कथम् इति चेत् श्रूयतां शब्दार्थयोः अभेद स्वीकार मात्रेण तयोर मध्ये यहां वास्तविकः स्वाभाविकः कश्चन संबंध होती सच्च संबंधो नई वप्त्यज्जिते तम संबंधमादाय शष्टी च उपपाप्तिते अतः एव तस्यायं वाचकः तस्यायं वाचयिति प्रयोगः अपिसंगच्छन्ते अत्र हरिणापि भर्तृहरिणापि हरिनापि वाक्यपदीये प्रतिपादितमस्ति यत् अस्यायं वाचको वाच्य इति षष्ठ्या प्रतीयते शब्दार्थयोः तत्त्वमप्यतो व्यपदिश्यते पुनः श्रावयामि अस्यायं वाचको वाच्य इति षष्ठ्या प्रतीयते शब्दार्थयोः तत्त्वमप्यतो व्यपदिश्यते इति कोऽर्थः अस्याः कारिकायाः

తత్కథం భేదస్య వాస్తవిక గౌరయమిత్యభేదేన వ్యపదిశ్యం వాక్యపదీయకారేణ ఉంటే ఎన్న కైనచిత్వరీ సంబద్ధయోరే పదార్థయ సామానాక్యపదేశృశ్య రా పురుషోష్ ఇది పరస్పరసంబద్ధయో కనా వ్యవహారో నాస్తి తస్మాత్

ವಾಸ್ತವ ತದಂತರ್ಗತೆಯ ತತ್ಮ್ಯ ವಾಸ್ತವೇದಘಟಿತೀರ್ಷಕ ಪ್ರತಾತಗ್ರಾಹಕನರ್ಣಯ ಕಹಕೇತಗ್ರಹ ಕಥಂ ಜಾತೆ ಇಂ ಪಶ್ಯಾ ಸೇತಸ್ತು ಪದಪದಾ ಇತರೆತರಾಧ್ಯಾಸೂಪ ಯೋಯಂ ಶೋರ್ಥ

కేత్రహ వృద్ధవ్యవహారాద్భవతి కేచన దర్శనాను బ్రువతి తన్మత నిరసిం సంకేత్రాహక కచార ప్రస్తు నాగేన కం తదన్యా మతం చేవహారాత్తోపదేశాచేతో సంకేత్రహోవతి కెచన तनमतम अयुक्तम वृद्धव्यवहारा शक्तिग्रहो जायते न तो संक्रह येवृद्धव्यवहारो तो तो इति नाकेश सिद्धांत तरी सवय स्वयमेव कथं जाएत तस्केतग्रह प्रकारा जायते సంకేత్రహో నామృవార ఆప్పదేశ సంకేతా తస్మాత్ వృద్ధవ్యవహారా సంకేత్రహో జా కథనం అసంగతమే సత్ కం వృద్ధవ్యవహారే సంకేత ఆప్తోపదేశ సంకేతం చేయభాష్యకృతాదీనా సంవాద వర్త न्यायसूत्रमित्थमस्ति सामयिकत्वाच्छब्दादर्थसम्प्रत्ययस्य इति सूत्रव्याख्यानसन्दर्भे कोऽयम् समयो नाम इति प्रश्नं कृत्वा अस्य शब्दस्य इदमर्थजातमभिधेयम् अस्येदं नामधेयम् इत्यादिनियोगरूपः अस्माच्छब्दादयमर्थो बोद्धव्य इति नियोगश्चेति

एवञ्च वृद्धव्यवहारस्यैव सङ्केतो नाम कः इति प्रश्नङ्कृत्वा एतादृशवृद्धव्यवहार एव उत्तरत्वेन तत्र प्रदर्शितः तस्मात् स्पष्टं ज्ञायते यत् वृद्धव्यवहारः सङ्केतपर्यायः तस्मत् स्वेनेव स्वयं न ज्ञातुं शक्यते अतः वृद्धव्यवहारात् सङ्केतग्रहो नास्ति इति एवम् ईश्वरव्यवहारश्च अस्मात् पदादयमर्थो बोद्धव्यः इति ईश्वरसङ्केतोपि तत्र प्रदर्शितः किञ्च सारः अयमस्ति समयो नाम कः इति प्रश्ने वृद्धव्यवहारः ईश्वरव्यवहारश्च प्रदर्शितः तेन स्पष्टं ज्ञायते यत् वृद्धव्यवहारः सङ्केतपर्याय एव न तु सङ्केतग्राहकः इति केवलं न्यायभाष्यकृतां वचनमेवत्र प्रमाणं नास्ति

नकुलदंष्ट्रास्पृष्टा या काचिदौषधिः सा सर्पविषहन्ती इति आप्तोपदेशः तत्र सङ्केतत्वेन प्रदर्शितः तद्व्याख्यातृभिः अतः आप्ते आप्तोपदेशोऽपि सङ्केतपर्याय एव न तु सङ्केतग्राहकः एवञ्च न्यायसूत्रबलात् वैशेषिकसूत्रबलाच्च संकेता आप्तोपदेश वृद्ध व्यवहार पर्याय या इति ज्ञायते असमाच संकेतार शक्तिग्रहो भवतीत स्वीकार्यं न तु नहीं जाए कोक्तरित्या असमाच शब्दादयमर्थो बुद्धव्येदि ईश्वरसंकेत एव शक्ति ही इति संकेतस्य शक्ति बोधकत्वे न शक्ति तथा पिएदि हठार संकेतस्य शक्तित्व स्वीकारे

न तु वृद्धव्यवहारात् सङ्केतग्रहः अपि तु वृद्धव्यवहारात् शक्तिग्रह एव अर्थात् वृद्धव्यवहाररूपसङ्केतग्रहात् शक्तिग्रह इति यदुक्तम् तत्रार्थे नागेशः बहूनां ऋषीणां संवादमपि प्रदर्शयति प्रथमतः न्यायवाचस्पतिकाराणां संवादं प्रदर्शयति इत्थमस्ति न्यायवाचस्पतिकाराणां पङ्क्तिः सर्गादिभवां महर्षिदेवतानाम् ईश्वरेण साक्षादेव कृतःसङ्केतः तद्व्यवहाराच्च अस्मदादीनां सुग्रहःसङ्केत इति पुनः शृण्वन्तु कथमस्ति पङ्क्तिरिति सर्गादिभवां महर्षिदेवतानाम् ईश्वरेण साक्षादेव कृतस्सङ्केतः तद्व्यवहाराच्च अस्मदादीनां सुग्रहस्सङ्केत इति महर्षिदेवतानाम् ईश्वरेण सङ्केतः ज्ञापितः तेषां ऋषिदेवतानां व्यवहारात् अस्मदादीनामपि ईश्वरसङ्केतग्रहो भवति येन ग्रहेण शक्तिरनुमातुं शक्यते इति वाचस्पक्तिग्रन्थस्य आशयः एवञ्च ಅಸ್ಮ್ಗ್ರಂಥ ಸ್ಪಷ್ಟ್ಯವಹಾರ ಸಂಕೇತ ಪರ್ಯಾ ಸೇತೇಣ ಮಹರ್ಷಿದೇವತು ಯೋಗವಾಚಸ್ಪತ್ಯ ಸಂವಾ ಪ್ರದರ್ಶಯ ಯಾಯತೆ ಯಥಯೋಮ್ಯ ಶಕ್ತಿ ಸಂಬಂಧ ಅನಾತತೆ सा च शक्तिः सङ्केतगम्या भवति न तु सङ्केतेव शक्तिरिति तथा चोक्तं योगवाचस्पत्ये सर्वे च शब्दाः सर्वार्थाविधानसमर्थाः इति सर्वैरर्थैः शब्दानां सम्बन्धः सर्वैरर्थैः शब्दानां सम्बन्धः ईश्वरसङ्केतस्तु प्रकाशकः इति సర్వాధాన సమర్థి సర్వాపితమర్థ శబ్ద విద్యమానా శక్తే ఈశ్వర సంకేత ప్రకాశక ఇ స్పష్టమే యోగవాచస్పత ఉంది ఏం రీత్యా శబ్దే అర్థనిరుపితయాక్తే నిత్యస్వీకారా सङ्केतस्य तादृशशक्तिप्रकाशकत्वस्वीकारात् शक्तेश्च पदपदार्थसम्बन्धत्वस्वीकारादेव वैयाकरणा अपि नित्यशब्दार्थसम्बन्ध इति स्वीकुर्वन्ति तथा चोक्तं वाक्यपदीये शब्दार्थसम्बन्धा समां नाताः महर्षिभिः सूत्राणां सानुतन्त्राणां भाष्याणां प्रणेतृभिरिति

ईश्वरसङ्केतस्य तत् प्रकाशकत्वञ्च स्वीकुर्मः किन्तु सर्वेषां शब्दानां सर्वार्थाविधानसामर्थ्यं कथं स्वीकर्तुं शक्यते तथा सति सर्वेभ्योपि शब्देभ्यः सर्वार्थविषयकप्रतीतिरपि स्यादित्याक्षेपः स्यात् सत्यं खलु यदि सर्वे शब्दाः सर्वार्थाविधानसमर्थाः ತೆರೆ ಸರ್ವೇ ಶಬ್ದ ಸರ್ವಾವಿಷಯ ಪ್ರತೀತಿರ್ಬೋದು ಘಟಶ್ ಪಟವಿಷಯ ಪ್ರತೀತಿರ್ಬೋದು ಇ ಪ್ರಶ್ನ ಉದೇತ್ಯವ. ಉದೇತ್ಯ ಪ್ರಶ್ನೆ ಉಚ್ಯತೆ ಶಬ್ದನಾೈ ಸಂಬ ಯೋಗಿಗಮ್ಯ ಅಸ್ಮದಿ ಸಾಧಾರಣಪುರುಷಗಮ್ಯ ದೋಷ ಶಬ್ದನಾ ಅರ್ಥೈಸ್ ನಿತ್ಯೇ ಸಬಂಧೆ ಸತ್ಯ

అస్మాభిస్ూ శబ్దాం సహ సంబంధే సత్యపి సత్య సో నృహీత ఇది ఘటశబ్ద నస్మాన్ ప్రతి పటవిషయకబోధం జనయతిోషబ్దా సర్వాచకా ప్రసంగ తత్ప్రసంగే ప్రాసంగికం విచారాంతరమప్యుపస్థాపతి నాగేష మయా पाठरंभे प्रतिज्ञा युत पाठेस्ट बहूनाष प्रसंगा नशक्यते निर्धारय नक्यदनस प्रकृते योगीना परारूपवाच प्रत्यक्ष प्रवृत्ता परारूपवाच प्रत्यक्ष संबंध

ఏం పూర్ణత ప్రాసంగికమేత కథనం యోగి పరారూప పరారూపవాక్ ప్రత్యక్షాది పరారూపాయా వాచ యోగబల ప్రత్యక్షే తార్యభూతనా శబ్దాం ప్రత్యక్ష అర్థప్రత్యక్ష కథం జానాభావాబంధ ప్రత్యక్షం తేషాం ఇది ప్రశ్న అవశ్యం తత్ర ఉదేతి తాగేషేన తావంక్తం ఉభయూప పరాప్రత్యక్షా యోగి సర్వాథవిషయక ప్రతీతి పరారూపాయా వాచ యోగబల ప్రత్యక్షం కథం జాయతే జాయ్ తత్ర శబ్దానాం प्रत्यक्षत्वं भवत। भवतु परारूपाया वाचा प्रत्यक्षत्वे तत्कार्यभूतानां शब्दानां प्रत्यक्षत्वं भवतुना किन्तु योगिनां सर्व अर्थविषयक प्रत्यक्षं कथं जायते एवंच अर्थविषयक प्रत्यक्षत्वाभावे संबंधित द्वीय प्रत्यक्षाभावात शब्दार्थयोर्मध्ये विद्यमानस्य संबंधस्य अप्रत्यक्षत्वं नस्यात् इति प्रश्न इदानीं अवशिष्टोति चेत् नामरूपे व्याकरणवाणी इति श्रुत्य कीदृशी श्रुतिः नामरूपे व्याकरवाणी इति श्रुत्य शब्दार्थयोः ब्रह्मरूपत्वेन उभयरूपत्वं परारूपवाग्ब्रह्मणः इति प्रतिपादितं वर्तते स्फोटात्मकब्रह्मण एव शब्दात्मकम् अर्थात्मकञ्च जगत् कार्यम् इति तदर्थः कारणाच्च अभिन्नं कार्यम् एवञ्च तदभिन्नाभिन्नस्य तदभिन्नत्वमिति नियमेन शब्दाभिन्ना परा वाक् तदभिन्नः अर्थः अतः शब्दाभिन्नोऽर्थ इति शब्दार्थयोः अभेदोऽपि सिध्यति तथा च एकस्य प्रत्यक्षे उभयोरपि प्रत्यक्षत्वात् सम्बन्धस्यापि प्रत्यक्षत्वं योगिनां ननु परारूपवाचः इदानीमुक्तरीत्या शब्दार्थ उभयात्मकत्वे योगिनां शब्दप्रत्यक्षे सति तदभिन्नार्थप्रत्यक्षमपि जायते इत्यादिरीत्या सम्बन्धप्रत्यक्षं योगिनाम् उपपादयितुं शक्यते किन्तु तत्रैव किं प्रमाणम् इति आशङ्कायां वाक्यपदीयमुद्धरतिग्रन्थकर्ता तथा चोच्यते वाक्यपदीये क्रियाशक्तिप्रधानायाः शब्दशब्दार्थकारणं प्रकृतेः बिन्दुरूपिण्याः शब्दब्रह्माभवत्परा क्रियाशक्तिप्रधानायाः शब्दशब्दार्थकारणं प्रकृतेः बिन्दुरूपिण्याः शब्दब्रह्माभवत्परा इति शब्दः शब्दार्थः शब्दशब्दार्थकारणं यत् शब्दब्रह्म वर्तते अर्थात् परारूपवाक् तत् क्रियाशक्तिप्रधानायाः बिन्दुरूपिण्याः प्रकृतेः अभवत् इति कारिकायाः अन्वयः कारिकाया अर्थस्तु शब्दतदर्थकारणं शब्दब्रह्म क्रियाशक्तिप्रधानायाः बिन्दुरूपिण्याः प्रकृतेः साङ्ख्यसिद्धायाः गुणत्रयात्मिकायाः अभवत् इति

बिन्दुपदवाच्या प्रकृति क्रियाप्रधानारूपान्तरेण परिणमनशीला तत एव बिन्दुपदवाच्यायाः परावागात्मकं शब्दब्रह्म अभवत् इति कारिकाया अर्थः ततश्च परात्मकाच्छब्दब्रह्मणः क्रमेण नामस्थूलात्मकं जगदभूदित्यर्थः एवञ्चस्माद्वाक्यपदीयग्रन्थात् स्पष्टमेव ज्ञायते यत् परारूपवाचः शब्दब्रह्मत्वं ततश्च नामरूपात्मकजगतः उत्पत्तिश्च अतः पूर्वोक्तरीत्या योगिनां प्रत्यक्षोपपादनं युज्यत एव इदानीम् एका शङ्का उदेति अस्तु एतावत्पर्यन्तं यत् प्रतिपादितं योगानां परारूपवाक्प्रत्यक्षात् तदभिन्नर्थप्रत्यक्षमपि भवति तदभिन्नकार्यभूतशब्दप्रत्यक्षमपि भवति इत्यादिकं सर्वं स्वीकुर्मः किन्तु शब्दब्रह्म तावत् यद्वर्तते तद् नित्यम् इति काचन प्रथा वर्तते भवता अस्मिन् प्रसङ्गे वाक्यपदीयकारिकानिरूपणावसरे बिन्दुरूपिण्याः प्रकृतितः शब्दब्रह्मा अभवत् इति व्याख्यातम् अस्माभिः

प्रकृतग्रन्थस्य च का सङ्गतिरिति चेत् यदा योगिनां परावाक्प्रत्यक्षत्वोपपादनसन्दर्भे परावाचस्वरूपम् प्रदर्शितं बिन्दुरूपिण्याः प्रकृते शब्दब्रह्मा भवदिति तदा इयमाशङ्का भवति यत् शब्दब्रह्मणः प्रकृतेः उत्पत्तिस्वीकारे यज्जन्यं तदनित्यमिति व्याप्त्या

ಪ್ರಳೆಯಂತಂ ಯಾವತ್ ಸ್ಥಿ ಘಟಾದಿತ್ ಮಧ್ಯೆನಾಶಾಂಭಿನ ಸಾಪೇಕ್ಷತ್ಯಸ್ವೀಕಾರಾತ್ ನ ದೋಷ ಶಬ್ದಬ್ರಹ್ಮಣ ನಿತ್ಯಲಂ ಯುಕ್ತ ಪ್ರಮ್ ಅದು ಶ್ರುತಿಯ ವರ್ತಂತೆ ಬಹ್ವೀಶ್ರುತಿರುಖತಿ ನಾಗೇಶ ತತ್ರ ಪ್ರಸಂಗೇ ಪರವಾಚ ನಿತ್ಯಸಮನಪರ ಪ್ರಸಂಗೇ वाचः शब्दब्रह्मणः परा पश्यन्ति मध्यमा वैखरी इति शब्दप्रभेदानपि प्रदर्शयति एकैकां एक श्रुतिं पश्यामः तथा च श्रुतयः इत्थं वर्तन्ते सूक्ष्मामर्थेन अप्रविभक्ततत्त्वाम् एकां वाचमभिष्यन्दमानां तामन्ये विदुरन्यामिव च नानारूपामात्मनि सन्निकृष्टां प्राणापानां देवी वाग्वै नित्यं स्मतिष्ठति स्थानेषु विवृतो भायौ कृतपरकृतवर्णपरिग्रहा वैखरीवाक्प्रयोक्तॄणां प्राणवृत्तिनिबन्धनी केवलं बुद्ध्युपादानक्रमरूपानुपातिनी प्राणवृत्तिमनुक्रम्य मध्यमावाक्प्रवर्तते अविभागा तु पश्यन्ती सर्वतः संहृतक्रमा स्वरूप ज्योतिरेवान्तः परा वागनपायिनी इति एते सा, एतासां श्रुतीनाम् अर्थस्तिथं ज्ञातव्यः प्रथमश्रुतिं पश्यन्तु सूक्ष्मां सूक्ष्मरूपामित्यर्थः अर्थेन न, न प्रविभक्तम् अर्थाद्भिन्नं तत्त्वं यस्याः तां सूक्ष्मरूपामिति सा च सूक्ष्मरूपा वाक् एकैव किन्तु उपाधिभेदाद् उपाधिभेदाद्भिद्यते इत्याशयेन श्रुतौ एकाम् इति शब्दः प्रयुक्तः अभिष्यन्दमानाम् इत्यस्य शब्दार्थरूपविशेषेण अभिव्यज्यमानाम् इत्यर्थः एवञ्च एकैव श्रुतिः एकैव वाक् शब्दार्थरूपेण अभिव्यज्यते इत्यर्थः पर्यस्यति अन्ये ताम् एकाम् అన్యామి భిన్నూపా ఆత్మని చిత్తే సన్నివిష్టా విదు జాన ఏ వాక్ ఉపాధిభేదేన భిదే ఏ తహస్యం నీ నాారూపా పశ్యీతి ప్రథమశ్రుతేథ ఏక్రతిపాదనై నిత్యమతిపాదితం अतः भवत्येषा श्रुतिः वाचो नित्यत्वप्रदर्शने प्रमाणम् अनन्तरं याः श्रुतयोऽत्र प्रदर्शिताः ताः वाचः परा पश्यन्तीत्यादिभेदप्रदर्शनपराः तथा हि एवं भूता वाक्चतुर्विधा परा पश्यन्ति मध्यमा वैखरीति एवं भूता वाग्नम एवं प्रथमश्रुतौ यदुक्तं शब्दार्थविशेषरूपेण अभियुज्यमाना वाक्या वर्तते చతుర్విధ వర్తా పరా పశ్యీ మధ్యమాైఖరీతి అత్తరత్తర అత్ర బోధ్యం స్థూలక్రమేణి అదర్శి ప్రదర్శితావ్రథమం స్థూలతమాం వైఖరీం వివృణోతి ప్రాణపానెత్యా సర్వేషాం ప్రాణినాం వారంతరే మధ్యే వాగ్రూపాీ నిత్యం తిష్టతి స్మ ప్రయోణ ప్రాణవృత్తినిబంధిని ప్రాణవ్యాపారావ్యక్ సైవక్ స్థానూ కంఠాదిషు వాయో వివృతే వివర్త ప్రాప్తే సతి కృతవర్ణపరిగ్రహా కకారాదివర్ణ రూపా పరశ్రవణగ్రాహ్యా ಮಧ್ಯಮವಾಚ ವಿವೃೋತಿ ಕೇವಲ ಇೃತ್ತಮನುಸೃತ್ಯ ತತ್ತ್ಶಬ್ತತ್ತದರ್ಥವಿಶೇಷೋಲ್ಲಿಖಿನ್ಯ ಬುಧ್ಯಾ ವಿಷಯೀಕೃತ ಪರಶ್ರವಣಗ್ರಹಣಯೋ ಸೂಕ್ಷ್ಮ ಮಧ್ಯಮ್ಯವಿಭೇತ ಪಶ್ಯಂತೀವಾಚ ವಿವೃೋತಿ ಅವಿಭಾ ಕಾರ್ಯಕಾರಣವಿ सर्वत सम्हरत क्रम वर्ण क्रम रहिता योगिनां समाधो सविकल्पक ज्ञान विषयी भूतावाक पश्यंती इति शब्देना विधीयते अंतः मूलाधारे स्वरूपज्योति ज्योतिहि अनपायिनी अर्थात उक्तरीपत्या सूक्ष्म रूपा इत्यवाज्ञा वर्तते सा परा शब्देना विधीयते इति श्रुति नाम अर्थ एताभि స్పష్టమే ప్రతిపాదతి పరారూపవాచో నిత్యత్వమితి నిత్యమితి అత్యా ప్రకృతితో ఉత్పత్తిర్నామ వ్యవహార నిత్యం స్వీకర్తవ్యం సిద్ధాంత ప్రియ ఛాత్ర అస పాఠస్ అయంతి అంశ ప్రయాసేన శబ్దా నిత్యత్వం సాధితం తథాసతి प्रसङ्गसङ्गत्या शब्दस्य नित्यत्वप्रतिपादके ग्रन्थान्तरे कैयटव्याख्यायां दोषमाशङ्क्य परिहरति नागेशः तथा च अयं प्रसङ्गः एवं वर्तते सिद्धे शब्दार्थसम्बन्धे इति एकं वार्तिकं तत्र सिद्धशब्दः नित्यपर्यायः कुत्र कुत्र तस्य अन्वयः इति प्रश्ने शब्दे अर्थसम्बन्धे इत्यत्र नित्यत्वार्थकसिद्धशब्दस्य अन्वयः इति कश्चन पक्षः तत्राशङ्का कृता यत् शब्दस्य नित्यत्वात् भवतु सिद्धे शब्दे इति अन्वयः किन्तु अर्थस्य अनित्यत्वात् अर्थेन सह सम्बन्धस्याप्यनित्यत्वं स्यात् तथा सति सिद्धे अर्थसम्बन्धे इति अन्वयः कथं युज्यते इति

तादात्म्य व्यंग्यः कारणता वच्छेदकी भूतः धर्मः सम्बन्धः शक्ति रीतितदर्थः सचनित्यः शब्दस्य नित्यत्वेन तन्निष्ठ कारणता वच्छेदक धर्मस्य अनित्यत्वौचित्यात अतो न कश्चित् दोषः छात्रा एतावता अयम् पाठः समाप्तिं एत समाप्तिंग गच्छति समापनात् प्राक् सिंहावलोकन्यायेन संक्षेपेण अस्य पाठस्य सारं पश्यामः पाठोऽयम् एकं विषयम् अवलम्ब्य न प्रवृत्तः अपि तु प्रासङ्गिकविचाराः अधिकाः सन्ति अस्मिन् पाठे अग्निशब्दोच्चारणे दाहापत्तिवारणाय तादात्म्यम् आरोपिताभेदघटितं स्वीकर्तव्यम् इति विगते पाठे निरूपितं किन्तु प्रकृते पाठे शब्दार्थयोरुभयोरपि बौद्धत्वं स्वीकृत्य बुद्धो विद्यमानयोः तादात्म्यस्वीकारात् न दाहापप्तिः अतः वास्तवाभेदघटिततादात्म्यस्य स्वीकारेऽपि इति निरूपणेन पाठोऽयमारब्धः तदनु वृद्धव्यवहारात् आप्तोपदेशाच्च सङ्केतग्रहो भवतीति केषाञ्चन मतमनूद्य दूषितम्

योगी नाम सर्वे भोपि शब्दे भ्यासर्वार्थ कथम जायते इत्याशंक्य परावा चाहा शब्दार्थ उभयरूपत्वात योगबले शब्द जाते शब्द प्रपच्छे जाते तदभिन्नस्यार्थस्यापि प्रपच्छम संभवपच्ये तिन्यूरुपितम् तत्त्यजसंदर्भे परावा चाहा प्रसंगागताहि ति श्रितिस्मृति प्रमाणाभ्याम सविस्तर परावश्यं मध्यमा वैखरी इति भेदाः वर्णिताः येते पाठस्य सारभूता अंशः एते सर्वेषुंषाः छात्रेहि सम्यक् गृहीताः इति विश्वस्य अयं पाठः विरम्यते नमस्कारः